श्री गुरुभ्यो नमः। परिभाषेन्दुशेखर ग्रंथे इतः पूर्वं भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषा पठिता पाठिता च। ततः समानंतर परिभाषा अस्ति भाव्यमानोपि उकारः सवर्णान् गृह्णाति इति। इतः पूर्वं भाव्यमानेन सवर्णानां ग्रहणं न इति परिभाषया अयं विषयः प्रतिपादितः। अण् सवर्णानां ग्राहकः अवर्णान् अण् सवर्णानां बोधकः इति अनिरुत्सवर्णस्य च प्रत्ययः इति सूत्रेण सिद्धम्। तथापि स एव अण् यदा भाव्यमानः अस्ति, यदा विधीयमानः अस्ति, यदा विधेयः अस्ति, तदानीं विधेयभूतः अण् स्वसवर्णानां बोधकः न भवति इति अयं सारः। भाव्यमानेन सवर्णानां ग्रहणं न इति। भाव्यमानेन अण्वर्णेन भाव्यमानेन अणा यः अण् भाव्यमानः अस्ति तेन अणा सवर्णग्रहणं सवर्णबोधः न क्रियते इति उक्तम्। तस्य अपवादत्वेन अन्या काचन परिभाषा इदानीं पठ्यते। अण् विद्यते, अण् बोध्य अण् प्रत्याहार बोध्य वर्णानां मध्ये उकारोपि अन्यतमः। अयि उण् इत्यत्र उकारोपि अस्ति। ऋलुक् ए ओम् ऐ औच् हयवरट लण् इति परनकारपर्यन्तं परत्र विद्य पूर्वनकारः परनकारः इति द्वौ नकारौ माहेश्वरसूत्रे। अयुण् इत्यत्र नकारः पूर्वनकारः। ऋलुक् ए ओम् ऐ औच् हयवरट् लण् इति नकारः परनकारः। अनिरुत्सवर्णस्य च प्रत्ययः इति सूत्रे अण् इति अयं प्रत्याहारः पूर्वनकारम् आदाय उत्पादितः अथवा परनकारम् आदाय कृतः इति संशये अनिरुत्सवर्णस्य च प्रत्ययः इति सूत्रे परनकारः एव इति निर्णयः। एवञ्च अण् प्रत्याहारबोध्य वर्णानां मध्ये उकारः अपि अन्यतमः। तर्हि भाव्यमानः अण् सवर्णान् न गृह्णाति इत्युक्ते अण् मध्ये उकारोपि अस्ति अथवा अण् प्रत्याहारबोध्यः उकारोपि अस्ति इति कारणात् उकारः अपि यदा विधेयः विधीयमानः भाव्यमानः अस्ति तदानीं सः उकारः स्वसवर्णानां बोधकः न भवति। उकारः स्वसवर्णान् न गृह्णाति इति किल। परन्तु तथा न इतर अण् विषये तावत् सवर्णग्रहणं नास्ति। उकारः तावत् स्वसवर्णान् गृह्णाति ग्राहयति बोधयति एव इति वदति। भाव्यमानः अपि उकारः सवर्णान् गृह्णाति इति। किमर्थम् एवम् इत्युक्ते फलम् उद्दिश्य एव सर्वा अपि परिभाषा अस्ति। तत्र किं फलम्? अस्माकं अमु असौ अमु इति रूपं विद्यते किल। तत् कथं सिद्ध्यति? इतः पूर्वमेव उक्तम्। अदस् इति सकारान्तं प्रातिपदिकं सर्वनामसंज्ञकं। ततः परत्र औ इति प्रत्ययः अदस् औ। विभक्तिप्रत्ययः परत्र विद्यते इति त्यदादीनाम् अह इत्यनेन अदस् इत्यत्र सकारस्य अ इति आदेशः। तर्हि अद अ औ इति। अद तत्र एकः अकारः परत्र अकारः उभयोः अतो गुणे इति पररूपं। तर्हि अद औ इति भवति। अद औ इत्यनयोः वृद्धौ कृतायाम् अदौ इति रूपं भवति। अदौ इत्यवस्थायाम्
अदसः असेः दात् उः दः मः इति एकं सूत्रम्। अर्थः अदस् शब्दः अस्ति वा, अदसः तस्य शब्दस्य तस्य प्रातिपदिकस्य अवयवीभूतः यः दकारः तस्मात् परत्र विद्यमानस्य वर्णस्य उकारः आदेशः। अयम् एकः। अदौ अत्र अयम् अदस् सम्बद्धः एव। अत्र अद इति अदस् सम्बद्ध दकारः विद्यते अवयवीभूतः, तस्मात् परत्र कः विद्यते, औ विद्यते। औ इत्यस्य अदसः असेः धातु उः, तर्हि केवलम् उ इति आदेशः। तत्र औ इत्यस्य स्थाने यदि ह्रस्व उकारः स्यात् तर्हि अमु इत्येव रूपं सिद्ध्येत्। अस्माकं तु अमू इति दीर्घान्तरूपम् इष्टम्। अयम् उकारः यद्यपि अण् मध्ये अस्ति, अतः अनुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण स्वसवर्णानाम् 18 उकाराणां ग्राहकः बोधकः भवितुम् अर्हति। अयम् उकारः कः? अदसोसेर् धातु उः इत्यत्र विद्यमानः उकारः। तथापि कथम् अस्ति अत्र सूत्रे? विधेयः अस्ति, उकारः विधीयते। एवञ्च विधीयमानः अण् वर्णः स्वसवर्णानां बोधकः न भवति इति पूर्वपरिभाषा। एवञ्च तया परिभाषया उ इत्युक्ते ह्रस्व उकारः एव ग्राह्यः, दीर्घाः न ग्राह्याः। यदि दीर्घादयः न गृह्यन्ते तर्हि अदौ इत्यत्र औकारस्य अस्माकं तावत् ऊकारः आदेशः इष्टः, तेन अमू इति रूपं सिद्ध्येत्। परन्तु तदर्थम् अवकाशः एव नास्ति किल। तदर्थं यद्यपि अयम् अण् विधीयमानः अस्ति, उकारः, अयम् उकारः अण् प्रत्याहार बोध्यः विधीयमानश्च अस्ति, तथापि केवलम् उकारस्य सवर्णानां ग्रहणं न इति निषेधः नास्ति। तर्हि भाव्यमानोऽपि उकारः स्वसवर्णान् गृह्णाति इत्यनेन अयम् उकारः अदसः असेः दात् उः इति सः उकारः यद्यपि अण्, यद्यपि विधीयमानः, तथापि तस्य सः निषेधः नास्ति इति कारणात् 18 उकाराणां प्राप्तिः भवति, 18 उकाराणां बोधकः भवति अयम् उकारः। एवञ्च 18 उकाराणां मध्ये लक्ष्ये अमू अदौ इत्यत्र औकारः दीर्घः, उद्देश्यं तावत् दीर्घरूपं विद्यते इति कारणात् दीर्घस्य दीर्घः एव अन्तरतमः इति कारणात् 18 उकाराणां मध्ये उ इति प्रवर्तते। तर्हि अदौ औ इत्यस्य स्थाने उकारः अदू इति भवति। तदनन्तरं तस्मिन्नेव सूत्रे दः मः इति एकः अंशः। दः इति षष्ठी एकवचनं, मः इति प्रथमा एकवचनं। तर्हि दः दकारस्य स्थाने मः मकारः आदेशः। एवञ्च अदू इत्यत्र दकारस्य यदा म आदेशः तर्हि अमू इति रूपं सिद्ध्यति। अतः एतादृशरूपसिद्धये इयं परिभाषा अस्माकम् आवश्यकी। ननु एवम् अदसः असेः इत्यादिना अमू इत्यादौ दीर्घविधानं न स्यात्, अतः दीर्घः न सिद्ध्यति। अत आह दीर्घसिद्ध्यर्थम् इयं परिभाषा। दिवउत् ऋतउत् इति तपरकरणम् अस्याः ज्ञापकम्। तित्स्वरितम् इति सूत्रे भाष्ये स्पष्टा एषा। भवतु एवम् एका परिभाषा प्राचीना अस्ति। सा पाणिनिव्याकरणे इष्टा इत्यत्र गमकं किं विद्यते, ज्ञापकं किं विद्यते इति चेत् ज्ञापकम् अस्ति। दिव उत् ऋत उत् इति सूत्रद्वये तपरकरणमेव ज्ञापकम्। अर्थात् दिव उत् इति विद्यते किल, दिव उत्, तत्र ह्रस्व उकारः विधीयते, ह्रस्व उकारः विधीयते। तत्र ह्रस्व उत् इति ह्रस्व उकारः विधीयते, ऋत उत् इत्यत्रापि ह्रस्व उकारः विधीयते। तत्र उत् इति तपरकरणम् अस्ति। किमर्थं तपरकरणम् अस्ति इति पृष्टे, तपरकरणस्य फलं किम् इति पृष्टे, तपरस्तत्कालस्य वस्तुतः अनुदित्सवर्णस्य च प्रत्ययः इति सूत्रेण उ इत्युक्ते 18 उकाराणां प्राप्तिः।
यदा तावत् ह्रस्व उकाराः एव उद्दिश्यन्ते इष्टाः, ह्रस्व उकाराः एव इष्टाः, तदानीं तपरकरणं तपरः तत्कालस्य इति। एवञ्च तपरकरणेन ह्रस्व उकारः एव प्राप्नुयात् इति बुद्ध्या एव पाणिनिः उत् इति उक्तवान् स्यात्, ऋत उत् दिव उत् इति भवतु। परन्तु तत्र प्रश्नः भवति, किमर्थं तपरकरणं व्यर्थं? किं कारणं? दिव उत् ऋत उत् इत्यर्थे ऊ विधीयते किल? आम्, अयम् अण् मध्ये अन्तर्भूतः, अण् प्रत्याहार अन्तर्भूतः, अण् प्रत्याहार बोध्यः। तर्हि भाव्यमानः अण् सवर्णान् न गृह्णाति इति निषेधः विद्यते इति कारणात् ऋत उत् दिव उत् इत्यत्र ऋत उः इति उक्ते एव ह्रस्वाः एव प्राप्नुवन्ति, दिव उत् इत्युक्ते एव ह्रस्वाः एव प्राप्नुयन्ति, ह्रस्वाः एव प्राप्नुयुः, दीर्घाः प्लुताश्च नैव प्राप्नुयुः इति दीर्घप्लुतानां व्यावृत्त्यर्थं तपरकरणं किमर्थम्? आवश्यकता एव नैव प्राप्ताः किल इति प्रश्नः। दिव उत्, परन्तु सर्वत्र उभयत्र पाणिनिः तपरकरणं करोति। तेन किं ज्ञायते? यद्यपि भाव्यमानः सवर्णान् न गृह्णाति इति परिभाषा अस्ति, तथापि तस्याः अपि बाधिका भाव्यमानोऽपि उकारः सवर्णान् गृह्णाति एका परिभाषा अस्ति। तर्हि तस्याः परिभाषायाः साहाय्येन यदि अहम् इत्युक्ते पाणिनिः यदि दिव उः ऋत उः इति कुर्यात् पाणिनिः, तदानीम् उ इति अनेन सर्वेषामपि 18 उकाराणां प्राप्तिः स्यात्। मम तु 18 उकाराणां मध्ये ह्रस्व उकाराः एव इष्टाः इति प्राप्तानां दीर्घानां प्लुतानां च व्यावृत्तये तपरकरणं सार्थकमेव। एवञ्च तपरकरणं प्रथमं व्यर्थं सत् अस्याः परिभाषायाः अङ्गीकारं स्वशास्त्रे ज्ञापयति। तदनन्तरं तया परिभाषया अत्र दीर्घप्लुतानां तावत् प्राप्तानां दीर्घप्लुतानां निषेधः भवतु इति तदर्थं तपरकरणं कृतवान् इति तदेव एतत् परिभाषायाः ज्ञापकम्। दिव उत् ऋत उत् इति तपरकरणम् अस्याः ज्ञापकम्। एषा कुत्र स्पष्टा इत्युक्ते तित्स्वरितम् इति सूत्रे भाष्ये इयं परिभाषा स्पष्टा विद्यते। समाप्तम्। ततः वर्णाश्रये नास्ति प्रत्ययलक्षणम् इति एका परिभाषा। ननु गवेहितं गोहितम् इत्यादौ प्रत्ययलक्षणेन अवाद्यादेशापत्तिः अत आह वर्णाश्रये नास्ति प्रत्ययलक्षणम्। अयम् अन्यः विषयः। इदानीं प्रत्ययाः बहुत्र लुप्यन्ते। यद्यपि प्रत्ययाः लुप्यन्ते तथापि प्रत्ययाश्रितकार्याणि अस्माभिः क्रियन्ते एव, कार्याणि एव इति तदर्थम् एकं सूत्रं कृतम् आचार्येण पाणिनिना। प्रत्ययलोपे प्रत्ययलक्षणं किमर्थम् इत्युक्ते इदानीम् एकं सुबन्तं शब्दं हलन्तं स्वीकुर्मः। मरुत् इति शब्दः, मरुत् इति प्रातिपदिकं, परत्र सु औजस् इति सुप्रत्ययः स इति अवशिष्यते। इदानीं तस्य सकारस्य हल्याभ्यो दीर्घात् शुचिस्य पृत्तं हल इति सकारः लुप्यते, विभक्तिप्रत्ययः लुप्यते। तर्हि मरुत् इत्येव अवशिष्यते। वयं मरुत् मरुतो मरुतः इति वदामः। इदानीं प्रश्नः, अपदं न प्रयुञ्जीत इति नियमः विद्यते। तर्हि पदमेव प्रयुञ्जीत। पदं नाम किं? सुबन्तम् अथवा तिङन्तमेव पदं। सुबन्तं नाम किं? यस्य शब्दस्वरूपस्य अन्ते सुप् विद्यते तत् शब्दस्वरूपं सुबन्तं। यस्य शब्दस्वरूपं नाम कश्चन शब्दः, यस्य शब्दस्वरूपस्य अन्ते तिङ् विद्यते तत् तिङन्तं। तर्हि अन्ते तिङ् स्यात्, परन्तु रामः विद्यते। रामः इति शब्दस्वरूपम्, अन्ते विसर्गः। विसर्गः कः इत्युक्ते सु औजस् इति सुप् स्थानिकः एव। सुप् प्रत्ययं स्थानित्वेन आश्रित्य एव अयं विसर्गः आगतः। एवञ्च रामः इत्यत्र सुप् श्रूयते, अतः सुबन्तम्, अतः पदं, तत्र चर्चा नास्ति, क्लेशः नास्ति। मरुत् इत्यत्र सु औजस् इति सुप्रत्ययः लुप्तः। तर्हि इदानीम् अस्याम् अवस्थायां मरुत् इति सुबन्तं नास्ति,
यदि सुबन्तं नास्ति तर्हि पदप्रयोगः पदत्वं नास्ति, प्रयोगः न कर्तव्यः। परन्तु मरुत् मरुतौ इत्येवं रीत्या सः शब्दः प्रयुज्यते कथम् इति प्रश्नः। एवं रीत्या बहवः प्रश्नाः आगच्छन्ति। सौलभ्यार्थम् अहम् एतत् स्वीकृतवान्। तदानीं पाणिनिः वदति प्रत्ययलोपे प्रत्ययलक्षणं। प्रत्ययः यद्यपि लोपं प्राप्तः लुप्तः तथापि प्रत्ययलक्षणं प्रत्ययनिमित्तकं कार्यं भवत्येव। लक्षणम् इति निमित्तकम् इति अत्र लक्षणं नाम निमित्तं, प्रत्ययलक्षणम् इति प्रत्ययनिमित्तकं कार्यं भवति इति अर्थः। तर्हि मरुत् इत्यत्र यद्यपि स इति सुपुप्रत्ययः लुप्तः तथापि सुप्रत्यये सति यद्यत् कार्यं तत्सर्वम् आश्रीयते एव, कर्तव्यमेव। सुप्रत्यये सति मरुत् इति सुबन्तं स्यात् किल। इदानीं यद्यपि सुप्रत्ययः लुप्तः तथापि तस्मिन् सति सुबन्तत्वं भवति किल समुदाये, तत् सुबन्तत्वम् अस्ति इति स्वीकर्तव्यम्। एवं च मरुत् इति सुबन्तमेव, एवं च पदमेव, अतः प्रयोग अर्हता विद्यते एव इति एवं रीत्या समाधानं कृतं प्रत्ययलोपे प्रत्ययलक्षणम् इति। अतः एतादृश अन्यत्र बहुत्र एतादृशस्थलेषु कार्यसिद्ध्यर्थम् इष्टरूपसिद्ध्यर्थं तत्सूत्रम् आवश्यकं। परन्तु अन्यत्र क्लेशः कुत्र? इदानीं गवेहितं गोहितं, गवेहितम् इति तावत् विग्रहः, गोहितम् इति समासः। गवेहितम् इति चतुर्थी एकवचनान्तं। तत्र लौकिकविग्रहः गवेहितम् इति। अलौकिकविग्रहः नाम व्याकरणशास्त्रे प्रक्रियाप्रदर्शनार्थम् अस्माभिः लौकिकविग्रह सदृशतया विग्रहः आश्रीयते। केवल प्रकृतिं प्रत्ययं च आश्रित्य विग्रहः प्रदर्श्यते। प्रकृतिकार्यं प्रत्ययकार्यम् इत्यादिकं तावत् नाश्रीयते। केवलं मूलभूतप्रकृतिं मूलभूतप्रत्ययं च आश्रित्य अस्माभिः विग्रहः प्रदर्श्यते। किमर्थं? शास्त्रकार्यार्थं। तस्य लौकिकविग्रहः इति नाम। इदानीं गवेहितम् इति तावत् तस्य अलौकिकविग्रहः इति नाम। गवेहितम् इति लौकिकविग्रहः, गो इति प्रातिपदिकं, ङे ङेभ्यां भ्यस् इति ङे इति चतुर्थी एकवचनं, ङे हित सु इति एवं रीत्या अलौकिकविग्रहः। तत्र यदा समासः इति संज्ञा सम्पूर्णस्य भवति, कस्य? गो ङे हित सु इति सम्पूर्णस्य समासः इति संज्ञा। यस्य समासः इति संज्ञा तस्य प्रातिपदिकमिति संज्ञा भवति कृत्तद्धितसमासाश्च इति। एवञ्च सम्पूर्णस्य प्रातिपदिकमित्यपि संज्ञा आगता। अन्यत् सूत्रं विद्यते, प्रातिपदिकस्य अवयवत्वेन यदा यः कश्चन सुप् प्रत्ययः विद्यते तस्य सुप्रत्ययस्य लोपः भवति, सुपो धातु प्रातिपदिकयोः। एवञ्च गो ङे ङे इत्यत्र ङकारस्य लशको अतज्यते इति संज्ञा लोपः ये इत्येव अवशिष्यते। परन्तु लोपः भवति इति तथैव मया उच्यते। गो ङे हित सु इति प्रातिपदिकं, प्रातिपदिकस्य अवयवत्वेन ङे सु इति उभौ स्तः, उभयोः सुपोः लोपः। तर्हि किं भवति? गोहित, गोहित नपुंसकत्वात् गोहितम् इति रूपं भवति। भवतु। इदानीं कश्चन पृच्छति, प्रत्यये लुप्तेपि प्रत्ययाश्रितं कार्यं कर्तव्यम् इति त्वया उक्तं किल, प्रत्ययलोपे प्रत्ययलक्षणम् इति। आम्, अत्र पश्यन्तु, गो ङे इत्यवस्थायां ङे इति प्रत्ययः लुप्तः, गवेहितम् इत्यत्र सः प्रत्ययः न श्रूयते। आम्, समासे न श्रूयते। आम्, तथापि गोहितम् इति समासे गोहित इति उभयोः मध्ये लुप्तप्रत्ययम् आश्रित्य, ङे इति प्रत्ययः लुप्तः, तम् आश्रित्य पूर्वस्य यदि किमपि कार्यं कर्तव्यं तर्हि तत् कर्तव्यमेव किल, प्रत्ययलोपे तदाश्रितं कार्यम् इति। तर्हि अत्र गो इति ओकारः विद्यते, ङे इत्यत्र ङकारलोपे कृते ये इति अवशिष्यते, गो ये इति। तर्हि तत्र ओकारस्य एचोयवायावः इति अवादेशः, गव् गवे इति वदामः किल, तद्वत् गव् इति।
एकारः नास्ति तत् त्यजामः तर्हि गविहितम् इति किल स्यात् एवञ्च एकारे ङे प्रत्यये चतुर्थी एकवचनप्रत्यये लुप्तेपि तदाश्रित अवादेशः कर्तव्यः किल किमर्थं न क्रियते लोके इति प्रश्नः ननु गवेहितं गोहितम् इत्यादौ प्रत्ययलक्षणेन अवाद्यादेशापत्तिः अवादेशः तदनन्तरं यदि तस्य वकारस्य लोपः तर्हि लोपः एवं रीत्या सर्वं कर्तव्यं किल इति पृच्छति तदानीं वदति वर्णाश्रये नास्ति प्रत्ययलक्षणं प्रत्ययलक्षणम् इत्युक्ते प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रत्ययनिमित्तकं कार्यं भवति इति उक्तं किल तत् कार्यं वर्णाश्रये नास्ति इत्युक्ते यदि किञ्चित् कार्यं वर्णाश्रितं कार्यं कर्तव्यं तर्हि कर्तव्यं कर्तव्यत्वेन इष्टं वर्णाश्रितं कार्यं प्रति लुप्तः प्रत्ययः निमित्तं न भवति प्रत्ययलक्षणम् इत्युक्ते प्रत्यये लुप्तेपि प्रत्ययनिमित्तकं कार्यं कुत्र न भवति वर्णाश्रितकार्यविषये न भवति कार्यं यदि वर्णाश्रितं स्यात् तर्हि न भवति तर्हि इदानीं किं पृष्टं गवेहितम् इत्यत्र गो इति ओकारस्य एचोयवायावः इति अवादेशः कर्तुं शक्यते किल इति पृष्टं किल आदेशः एव कार्यम् अवादेशः अवकार्यं तत् कार्यं कीदृशं विद्यते वर्णाश्रयः विद्यते तत् कार्यं वर्णाश्रयं विद्यते वर्णाश्रितं विद्यते वर्णः इत्युक्ते ओ इति एकं वर्णम् आश्रित्य एव अवादेशः प्राप्नोति तर्हि वर्णाश्रितं कार्यं यदि कर्तव्यं तर्हि प्रत्ययलोपे प्रत्ययलक्षणम् इति नियमः नास्ति एवञ्च तत्र ओकारस्य प्रत्ययः नास्ति इति कृत्वा प्रत्ययः अस्ति इति यदा आश्रयामः तदानीमेव ओ गो ये इत्यत्र एकारः अस्ति इति आश्रित्य अवादेशं कर्तुं शक्नुमः प्रत्ययनिमित्तं प्रत्ययः अस्ति इति नैव आश्रियते इत्युक्ते ओकारस्य अवादेशः नैव प्राप्नोति अतः गोहितम् इत्येव इष्टरूपं सुरक्षितं तथैव भवति तदनन्तरं वर्णप्राधान्यविषयमेतत् तत्त्वं च प्रत्ययलोपे इति सूत्रे स्थानिवत् इत्यनुवृत्त्या एव सिद्धे प्रत्ययलक्षणग्रहणं प्रत्ययस्य इतर अविशेषणत्वरूपं यत्र प्राधान्यं तत्रैव प्रवृत्त्यर्थम् इति एतत् सिद्धं भवतु वर्णप्राधान्यं च वर्णस्य इतर अविशेषणत्वरूपं प्रत्ययनिरूपितविशेष्यतारूपं च तेन गोहितम् इत्यादौ अवादिः न चित्रायां जाता चित्रा इत्यादौ अन्यः अकारः तदन्तात् ङीप् इति ङीप् च न इयम् अल्विधौ स्थानिवत्व अप्राप्तावपि प्राप्तप्रत्ययलक्षणविधेः निषेधिका इति स्पष्टं भाष्ये समाप्तम् इदानीं किञ्चित् वदति वर्णाश्रितं कार्यं नाम किम् इति वर्णाश्रये इति परिभाषायाम् अस्ति किल तर्हि वर्णाश्रये कार्ये इत्यर्थः वर्णाश्रयं कार्यं नाम किम् इत्युक्ते यस्मिन् कार्ये वर्णः प्रधानं विद्यते वर्णः एव प्रधानं विद्यते वर्णः अन्यं प्रति विशेषणं नास्ति तादृशकार्यमेव वर्णाश्रयकार्यं वर्णाश्रितकार्यं वर्णप्राधान्यविषयम् एतद्वाक्यं वर्णप्राधान्यविषयं वर्णस्य प्राधान्यं वर्णप्राधान्यं विषयः यस्य तत् वर्णप्राधान्यविषयम् इत्युक्ते यस्य वाक्यस्य यस्य कार्यस्य विषयः तावत् प्रधानतया वर्णः एव अस्ति तत् किमित्युच्यते वर्णप्राधान्यविषयं कार्यं विषयकं कार्यम् इति उच्यते वर्णप्राधान्यविषयमेतत् उदाहरणं पश्यामः प्रकृते गोहितम् इत्यत्र
अवादेशः भवतु इति प्रश्नः कृतः। कस्य? गो इति ओकारस्य अवादेशः इति। अवादेशविधायकं सूत्रं किं? एचोजवाजावः। एचोजवाजावः इत्यत्र एच् इति केवलं वर्णाः एव निर्दिश्यन्ते। एच् वर्णानाम् अवादेशः तावदेव। तर्हि वर्णप्राधान्यमस्ति। एवञ्च तत् कार्यं कीदृशं? वर्णाश्रितं कार्यं विद्यते। वर्णाश्रितं नाम वर्णप्राधान्यकार्यं। वर्णः नाम ओकाररूपः वर्णः एव प्रधानः अस्ति। कस्य कार्यस्य? अवादेशरूपकार्यं प्रति अथवा अयवायावरूपकार्यं प्रति एज्रूपवर्णाः एव प्रधानाः सन्ति इति कारणात्, वर्णप्राधान्यम् अस्ति इति कारणात् तत्र इयं परिभाषा प्रवर्तते। तेन प्रत्ययलोपे प्रत्ययलक्षणम् इति नास्ति, तेन अवादेशः न भवति, तेन गोहितम् इति इष्टरूपं सिद्ध्यति। वर्णप्राधान्यविषयम् एतत्। तत्त्वं च वर्णप्राधान्यं नाम किं? प्रत्ययलोपे तत् कथं सिद्ध्यति? कथं वा वदसि? इयं परिभाषा यस्मिन् कार्ये वर्णः प्रधानः, वर्णः एव प्रधानः, तत्र एव कार्ये इयं परिभाषा प्रवर्तते इति वदसि। तत् कथं वक्तुं शक्नोषि? कथं वा उच्यते इति पृष्टे तद्वदति। प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रे प्रत्ययलोपे इति पदं विद्यते, प्रत्ययलक्षणम् इत्यपि पदं विद्यते। पूर्वत्र स्थानिवदादेशो नल्विधौ इति सूत्रे स्थानिवत् इति विद्यते। पश्यन्तु, प्रत्ययलोपे अपि प्रत्ययनिमित्तकं कार्यं भवति इत्युक्ते किं तात्पर्यं? प्रत्ययः लुप्तः। यदि प्रत्ययः लुप्तः तर्हि कः परत्र भवेत्? अभावः भवेत्। अभावः अपि एकः आदेशः एव। तर्हि अभावरूप आदेशः विद्यते किल, तस्य स्थानिवदादेशः इति स्थानिवद्भावः भवेत्। अभावस्य स्थानिवद्भावः। प्रकृते गो ङे इत्यत्र ङे इति प्रत्ययस्य लोपः भवति। लोपः नाम अभावः। तर्हि गोहितम् इत्यत्र गोहित इति उभयोः मध्ये कः अस्ति? अभावः अस्ति। अभावः कः? आदेशः। आदेशः कः इव भवेत्? स्थानीवत् भवेत्। स्थानी कः? ङे इति प्रत्ययः। तर्हि अभावस्य स्थानिवद्भावेन प्रत्ययत्वं प्राप्नुयात् अभावस्य। तर्हि सूत्रे प्रत्ययलोपे इत्येव अस्तु, प्रत्ययलक्षणम् इति पदं मास्तु, स्थानिवति इति अनुवर्तते इति स्वीकुर्मः। प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्य प्रत्ययलोपे स्थानिवत् इत्युक्ते यत्र प्रत्ययः लुप्तः प्रत्ययलोपे अपि इत्युक्ते प्रत्यय अभावे विषये अपि प्रत्यय अभावः विद्यते किल, तत्र तस्य स्थानिवद्भावः भवेत् इत्युक्ते अपि गो इत्यत्र अवादेशस्य प्रसक्तिः स्यात्। गो इत्यत्र मात्र अन्यत्र सर्वत्र अन्यत्र कुत्र मरुत् इत्यत्र स्वीक्रियताम्। मरुतु सु इत्यत्र सु प्रत्ययस्य अभावः विद्यते, तस्मिन् अभावे स्थानिवद्भावं वयं स्वीकुर्मः। तर्हि अभावे तत्र सुप्रत्ययत्वं स्यात्। तदानीं स्वतः मरुत् इत्यस्य सुप्रत्ययान्तम् आगच्छति। एवञ्च प्रत्ययलक्षणमिति पदं न अपेक्षते। प्रत्ययलोपे इत्युक्ते एव स्थानिवत् पदस्य अनुवृत्त्या अयमर्थः सिद्ध्यति। तथापि पाणिनिः किं करोति? प्रत्ययलक्षणम् इति वदति। तेन किं ज्ञायते? प्रत्यये लुप्तेपि प्रत्ययाश्रितं कार्यं, प्रत्यये लुप्तेपि प्रत्ययाश्रितं कार्यं यदि कर्तव्यं तर्हि कर्तुं शक्यते इति ज्ञायते। तत् समानान्तरकक्षायां पश्यामः। श्रीगुरुभ्यो नमः।